ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। सत्यं वच्मि। अववक्तारम् अवदातारम् अवानूचानमवशिष्यम् अवपुरस्तात् अवदक्षिणातात् अवाधरातात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि प्रतीयेति त्वं चत्वारि वाक्पदानि त्वमवस्थात्रयातीतः त्वं कालत्रयातीतः त्वं शक्तित्रयात्मकः त्वं ब्रह्मा त्वं विष्णोस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वः।